दशकम् 66 नारायणाखिलगुरु भगवन्नमस्ते सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गोविन्द श्रीहरये नमः। उपयातानां सुदृशां कुसुमायुधभानपातविवशानाम् अभिवाञ्छितं विधातुं कृतमतिरपिता जगात वाममिव। गगनकथं मुनिनिवहं श्रावयितुं जकितकुलवधूधर्मं धर्म्यं खलु ते वचनं कर्म तु नो निर्मलस्य विश्वास्यम्। आकर्ण्यते प्रतीपां वाणी मेनीदृशः परन्धीनाः मामा करुणासिन्धो परित्यजेत् युतिचिरं विलयपुस्ताः। तासां हृदिथैर्लपितैः करुणाकुलमानसो मुरारे त्वं ताभे समं प्रवृद्धो यमुनापुलिनेषु काममभिरन्तुम्। चन्द्रकरस्य नन्दलसत् सुन्दरयमुनातटान्तवीदिषु गोपीजनतरीयैरपादितसंस्तरोऽन्यशीधस्त्वम्। सुमधुरनर्मालपनैः करसङ्ग्रहणैश्च चुम्बनोल्लासैः गाढालिङ्गनसङ्गैः त्वमङ्गनालोकमाकुलीचकृषे। वासोहरणदिने यद्वासोहरणं प्रतिश्रुतं तासां तदभिविभोरसविवश स्वान्तानां कान्तसुभ्रुवामदधाः। कन्दलितघर्मलेशं कुन्दमृदुस्मेरवक्त्रपातोजं नन्दसुतत्वां त्रिजगत्सुन्दरम् उपगुह्यनन्दिता बालाः। विरहेष्वङ्गारमयः शृङ्गारमयश्च सङ्गमे त्वं नितरामङ्गारमयस्तत्र पुनः सङ्गमेऽपि चित्रमिदम्। राधातुङ्गपयोधर साधुपरिरम्भलोलुपात्मानाम् आराधये भवन्तं पवनपुराधीश शमय सकलगधान्। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गोविन्द।